अथ द्वितीयोऽध्यायः। व्यास उवाच व्यास उवाच व्यास उवाच इति सम्प्रश्नसंहृष्टो इति सम्प्रश्नसंहृष्टो इति सम्प्रश्नसंहृष्टो विप्राणाम् रौमहर्षणिः विप्राणाम् रौमहर्षणिः विप्राणाम् रौमहर्षणिः प्रतिपूज्य वचस्तेषाम् प्रतिपूज्य वचस्तेषाम् प्रतिपूज्य वचस्तेषाम् प्रवक्तुमुपचक्रमे प्रवक्तुमुपचक्रमे प्रवक्तुमुपचक्रमे। सूत उवाच सूत उवाच सूत उवाच यम् प्रव्रजन्तम् अनुपेतमपेतकृत्यम् यम् प्रव्रजन्तम् अनुपेतमपेतकृत्यम् यम् प्रव्रजन्तम् अनुपेतमपेतकृत्यम् द्वैपायनो विरहकातराजुहाव द्वैपायनो विरहकातराजुहाव द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया पुत्रेति तन्मयतया पुत्रेति तन्मयतया तरवोऽभिनेदुः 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 तम् सर्वभूतहृदयम् तम् सर्वभूतहृदयम् तम् सर्वभूतहृदयम् मुनिमानतोऽस्मि मुनिमानतोऽस्मि मुनिमानतोऽस्मि। यस्वानुभावम् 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 अखिलश्रुतिसारमेकम् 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 अध्यात्मदीपम् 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 अतितितीर्षताम् तमोन्धम् अतितितीर्षताम् तमोन्धम् अतितितीर्षताम् तमोन्धम्। संसारिणाम् करुणयाः पुराणगुह्यम् संसारिणाम् करुणयाः पुराणगुह्यम् संसारिणाम् करुणयाः पुराणगुह्यम् तम् व्याससूनुमुपयामि तम् व्याससूनुमुपयामि तम् व्याससूनुमुपयामि गुरुम् मुनीनाम् गुरुम् मुनीनाम् गुरुम् मुनीनाम्। नारायणम् नमस्कृत्य नारायणम् नमस्कृत्य नारायणम् नमस्कृत्य नरम् चैव नरोत्तमम् नरम् चैव नरोत्तमम् नरम् चैव नरोत्तमम्। देवीम् सरस्वतीम् व्यासम् देवीम् सरस्वतीम् व्यासम् देवीम् सरस्वतीम् व्यासम् ततो जयमुदीरयेत् ततो जयमुदीरयेत् ततो जयमुदीरयेत्। मुनयः साधु पृष्टोऽहम् मुनयः साधु पृष्टोऽहम् मुनयः साधु पृष्टोऽहम् भवद्भिर्लोकमङ्गलम् भवद्भिर्लोकमङ्गलम् भवद्भिर्लोकमङ्गलम्। यत्कृतः कृष्णसम्प्रश्नो येनात्मा सुप्रसीदति यत्कृतः कृष्णसम्प्रश्नो येनात्मा सुप्रसीदति यत्कृतः कृष्णसम्प्रश्नो येनात्मा सुप्रसीदति। स वै पुंसाम् परो धर्मो स वै पुंसाम् परो धर्मो स वै पुंसाम् परो धर्मो यतो भक्तिरधोक्षजे यतो भक्तिरधोक्षजे यतो भक्तिरधोक्षजे। अहैतुक्यप्रतिहता ययात्मा सम्प्रसीदति अहैतुक्यप्रतिहता ययात्मा सम्प्रसीदति अहैतुक्यप्रतिहता ययात्मा सम्प्रसीदति। वासुदेवे भगवति वासुदेवे भगवति वासुदेवे भगवति भक्तियोगः प्रयोजितः भक्तियोगः प्रयोजितः भक्तियोगः प्रयोजितः। जनयत्याशु वैराग्यम् जनयत्याशु वैराग्यम् जनयत्याशु वैराग्यम्। ज्ञानम् च यदहैतुकम् ज्ञानम् च यदहैतुकम् ज्ञानम् च यदहैतुकम्
धर्मस्वनुष्ठितः पुंसाम् धर्मस्वनुष्ठितः पुंसाम् धर्मस्वनुष्ठितः पुंसाम् विश्वक्सेन कथासु यः विश्वक्सेन कथासु यः विश्वक्सेन कथासु यः नोत्पादयेत् यदि रतिम् नोत्पादयेत् यदि रतिम् नोत्पादयेत् यदि रतिम् श्रम एव हि केवलम् श्रम एव हि केवलम् श्रम एव हि केवलम् धर्मस्य ह्यापवर्गस्य धर्मस्य ह्यापवर्गस्य धर्मस्य ह्यापवर्गस्य नार्तोर्तायोपकल्पते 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 नार्तस्य धर्मैकान्तस्य नार्तस्य धर्मैकान्तस्य नार्तस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः कामो लाभाय हि स्मृतः कामो लाभाय हि स्मृतः कामस्य नेन्द्रियप्रीतिः कामस्य नेन्द्रियप्रीतिः कामस्य नेन्द्रियप्रीतिः लाभो जीवेत यावता लाभो जीवेत यावता लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा जीवस्य तत्त्वजिज्ञासा जीवस्य तत्त्वजिज्ञासा नार्तो यश्चेह कर्मभिः नार्तो यश्चेह कर्मभिः नार्तो यश्चेह कर्मभिः वदन्ति तत्तत्त्वविदः वदन्ति तत्तत्त्वविदः वदन्ति तत्तत्त्वविदः तत्त्वम् यज्ञानमद्वयम् तत्त्वम् यज्ञानमद्वयम् तत्त्वम् यज्ञानमद्वयम् ब्रह्मेति परमात्मेति ब्रह्मेति परमात्मेति ब्रह्मेति परमात्मेति भगवानिति शब्द्यते भगवानिति शब्द्यते भगवानिति शब्द्यते तच्छ्रद्धधानामुनयो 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 ज्ञानवैराग्ययुक्तया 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 पश्यन्त्यात्मनि चात्मानम् पश्यन्त्यात्मनि चात्मानम् पश्यन्त्यात्मनि चात्मानम् भक्त्या श्रुतगृहीतया भक्त्या श्रुतगृहीतया भक्त्या श्रुतगृहीतया अतः पुंभिर्द्विजश्रेष्ठा अतः पुंभिर्द्विजश्रेष्ठा अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः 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 स्वनुष्ठितस्य धर्मस्य स्वनुष्ठितस्य धर्मस्य स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम् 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 तस्मादेकेन मनसा तस्मादेकेन मनसा तस्मादेकेन मनसा भगवान् सात्वताम्पतिः भगवान् सात्वताम्पतिः भगवान् सात्वताम्पतिः श्रोतव्यः कीर्तितव्यश्च श्रोतव्यः कीर्तितव्यश्च श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा ध्येयः पूज्यश्च नित्यदा ध्येयः पूज्यश्च नित्यदा यदनुध्यासिना युक्ताः यदनुध्यासिना युक्ताः यदनुध्यासिना युक्ताः कर्मग्रन्थिनिबन्धनम् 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 चिन्तन्ति कोविदास्तस्य चिन्तन्ति कोविदास्तस्य चिन्तन्ति कोविदास्तस्य को न कुर्यात् कथारतिम् को न कुर्यात् कथारतिम् को न कुर्यात् कथारतिम्
शुश्रूषो श्रद्दधानस्य शुश्रूषो श्रद्दधानस्य शुश्रूषो श्रद्दधानस्य वासुदेव कथा रुचिः वासुदेव कथा रुचिः वासुदेव कथा रुचिः स्यान्महत्सेवया विप्राः स्यान्महत्सेवया विप्राः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवणात् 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 शृण्वताम् स्वकथाम् कृष्णः शृण्वताम् स्वकथाम् कृष्णः शृण्वताम् स्वकथाम् कृष्णः पुण्यश्रवणकीर्तनः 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 हृद्यन्तस्तो ह्यभद्राणि हृद्यन्तस्तो ह्यभद्राणि हृद्यन्तस्तो ह्यभद्राणि विधुनोति सुहृत्सताम् विधुनोति सुहृत्सताम् विधुनोति सुहृत्सताम् नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु अभद्रेषु नित्यम् भागवतसेवया नित्यम् भागवतसेवया नित्यम् भागवतसेवया भगवत्युत्तमश्लोके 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 भक्तिर्भवति नैष्टिकी भक्तिर्भवति नैष्टिकी भक्तिर्भवति नैष्टिकी तदा रजस्तमो भावाः तदा रजस्तमो भावाः तदा रजस्तमो भावाः कामदोबादयश्च ये कामदोबादयश्च ये कामदोबादयश्च ये चेतयेतैरनाविद्धम् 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 तितम् सत्त्वे प्रसीदति तितम् सत्त्वे प्रसीदति तितम् सत्त्वे प्रसीदति एवम् प्रसन्नमनसो एवम् प्रसन्नमनसो एवम् प्रसन्नमनसो भगवद्भक्तियोगतः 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 भगवत्तत्त्वविज्ञानम् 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 मुक्तसङ्गस्य जायते मुक्तसङ्गस्य जायते मुक्तसङ्गस्य जायते विद्यते हृदयग्रन्थिः विद्यते हृदयग्रन्थिः विद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः छिद्यन्ते सर्वसंशयाः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि क्षीयन्ते चास्य कर्माणि क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे दृष्ट एवात्मनीश्वरे दृष्ट एवात्मनीश्वरे अतो वै कवयो नित्यम् अतो वै कवयो नित्यम् अतो वै कवयो नित्यम् भक्तिम् परमयामुदा भक्तिम् परमयामुदा भक्तिम् परमयामुदा वासुदेवे भगवती वासुदेवे भगवती वासुदेवे भगवती कुर्वन्ति आत्मप्रसादनीम् कुर्वन्ति आत्मप्रसादनीम् कुर्वन्ति आत्मप्रसादनीम् सत्त्वम् रजस्तम इति प्रकृतेर्गुणास्तैः सत्त्वम् रजस्तम इति प्रकृतेर्गुणास्तैः सत्त्वम् रजस्तम इति प्रकृतेर्गुणास्तैः युक्तः परः पुरुष एक इहास्य धत्ते युक्तः परः पुरुष एक इहास्य धत्ते युक्तः परः पुरुष एक इहास्य धत्ते स्थित्यादये हरिविरिञ्चि हरेति संज्ञाः स्थित्यादये हरिविरिञ्चि हरेति संज्ञाः स्थित्यादये हरिविरिञ्चि हरेति संज्ञाः
श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः पार्थिवाद्दारुणो धूमः पार्थिवाद्दारुणो धूमः पार्थिवाद्दारुणो धूमः तस्मादग्निस्त्रयीमयः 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 तमसस्तु रजस्तस्मात् तमसस्तु रजस्तस्मात् तमसस्तु रजस्तस्मात् सत्त्वं यद्ब्रह्मदर्शनम् सत्त्वं यद्ब्रह्मदर्शनम् सत्त्वं यद्ब्रह्मदर्शनम् भेजिरे मुनयोथाग्रे भेजिरे मुनयोथाग्रे भेजिरे मुनयोथाग्रे भगवन्तम् अधोक्षजम् भगवन्तम् अधोक्षजम् भगवन्तम् अधोक्षजम् सत्त्वम् विशुद्धम् क्षेमाय सत्त्वम् विशुद्धम् क्षेमाय सत्त्वम् विशुद्धम् क्षेमाय कल्पन्ते येनुतानिह कल्पन्ते येनुतानिह कल्पन्ते येनुतानिह मुमुक्षवो घोररूपान् मुमुक्षवो घोररूपान् मुमुक्षवो घोररूपान् हित्वा भूतपतीनत हित्वा भूतपतीनत हित्वा भूतपतीनत नारायणकलाः शान्ता नारायणकलाः शान्ता नारायणकलाः शान्ता भजन्ति ह्यनसूयवः भजन्ति ह्यनसूयवः भजन्ति ह्यनसूयवः रजस्तमः प्रकृतयः रजस्तमः प्रकृतयः रजस्तमः प्रकृतयः समशीला भजन्ति वै समशीला भजन्ति वै समशीला भजन्ति वै पितृभूतप्रजेशालीन् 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 श्रियैश्वर्यप्रजेप्सवः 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 वासुदेवपरावेदा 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 वासुदेवपरामखाः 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 वासुदेवपरायोगा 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 वासुदेवपराः क्रियाः वासुदेवपराः क्रियाः वासुदेवपराः क्रियाः वासुदेवपरम् ज्ञानम् वासुदेवपरम् ज्ञानम् वासुदेवपरम् ज्ञानम् वासुदेवपरम् तपः वासुदेवपरम् तपः वासुदेवपरम् तपः वासुदेवपरो धर्मो वासुदेवपरो धर्मो वासुदेवपरो धर्मो वासुदेवपरागतिः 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 स एवेदम् ससर्जाग्रे स एवेदम् ससर्जाग्रे स एवेदम् ससर्जाग्रे भगवानात्ममायया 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 सदसद्रूपया चासौ सदसद्रूपया चासौ सदसद्रूपया चासौ गुणमय्या गुणो विभुः गुणमय्या गुणो विभुः गुणमय्या गुणो विभुः तया विलसितेष्वेषु तया विलसितेष्वेषु तया विलसितेष्वेषु गुणेषु गुणवानिव गुणेषु गुणवानिव गुणेषु गुणवानिव अन्तः प्रविष्टा भाति अन्तः प्रविष्टा भाति अन्तः प्रविष्टा भाति विज्ञानेन विजृम्भितः विज्ञानेन विजृम्भितः विज्ञानेन विजृम्भितः
यता ह्यवहितो वह्निः यता ह्यवहितो वह्निः यता ह्यवहितो वह्निः दारुष्वेकस्वयोनिषु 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 नानेव भाति विश्वात्मा नानेव भाति विश्वात्मा नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् भूतेषु च तथा पुमान् भूतेषु च तथा पुमान् असौ गुणमयैर्भावैः असौ गुणमयैर्भावैः असौ गुणमयैर्भावैः भूतसूक्ष्मेन्द्रियात्मभिः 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 स्वनिर्मितेषु निर्विष्टो स्वनिर्मितेषु निर्विष्टो स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भुङ्क्ते भूतेषु तद्गुणान् भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन भावयत्येष सत्त्वेन भावयत्येष सत्त्वेन लोकान् वै लोकभावनः लोकान् वै लोकभावनः लोकान् वै लोकभावनः लीलावतारानुरतो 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 देवतिर्यङ्नरादिषु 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 इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्वितीयोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।